वसुदेव सुतं देवं कंस चाणूरमर्दनं देवकी परमानंदं कृष्णं वंदे जगद्गुरुं कृष्णं वंदे जगद्गुरुं योगेशं सच्चिदानंदं वासुदेवं व्रजप्रियं धर्मसंस्थापकं वीरं कृष्णं वंदे जगद्गुरुं कृष्णं वंदे जगद्गुरुं। श्री गणेशाय नमः। अस्य श्री रामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप् छन्दः सीताशक्तिः श्रीमान् हनुमान कीलकम् श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्र जपे विनियोगः अथ ध्यानम् ध्यायेदाजानुबाहुन् धृतशरधनुषम् बद्धपद्मासनस्थम् पीतं वासोवसानन् नवकमलदल स्पर्धिनेत्रं प्रसन्नम् वामाङ्कारूढसीता मुखकमलमिलल् लोचनन्नीरदाभन् नानालङ्कारदीप्तन् दधत मुरुजटामण्डलं रामचन्द्रम् इति ध्यानम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसाम् महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामम् रामं राजीवलोचनं जानकी लक्ष्मणोपेतये जटामुकुटमण्डितम् सासितूणधनुर्बाण पाणिन्नक्तै चरान्तकम् स्वलीलया जगत्रातुम् आविर्भूतमजं विभुम्
राम रक्षां पठेत् प्राज्ञः राम रक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम् पापघ्नीं सर्वकामदाम् शिरो मे राघवः पातु शिरो मे राघवः पातु भालं दशरथात्मजः भालं दशरथात्मजः कौसल्येयो दृशौ पातु कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति विश्वामित्रप्रियश्रुति घ्राणं पातु मखत्राता घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु करौ सीतापतिः पातु हृदयै जामदग्न्यजित् हृदयै जामदग्न्यजित् मध्यं पातु खरध्वंसी मध्यं पातु खरध्वंसी नाभे जाम्बवदाश्रयः नाभे जाम्बवदाश्रयः सुग्रीवेशः कटीपातु सुग्रीवेशः कटीपातु सक्थिनी हनुमत्प्रभुः सक्थिनी हनुमत्प्रभुः ऊरु रघूत्तमः पातु ऊरु रघूत्तमः पातु रक्षः कुलविनाशकृत् रक्षः कुलविनाशकृत् जानुनी सेतुकृत् पातु जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः जङ्घे दशमुखान्तकः पादौ विभीषणश्रीदः पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः पातु रामोऽखिलं वपुः एतां रामबलोपेताम् एतां रामबलोपेताम् रक्षां यः सुकृती पठेत् रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री सचिरायुः सुखी पुत्री विजयी विनयी भवेत् विजयी विनयी भवेत् पातालभूतलव्योम पातालभूतलव्योम चारिणश्छद्मचारिणः चारिणश्छद्मचारिणः न द्रष्टुमपि शक्तास्ते न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रक्षितं रामनामभिः रामेति रामभद्रेति रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर् नरो न लिप्यते पापैर् भुक्तिं मुक्तिं च विन्दति भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण जगज्जैत्रैकमन्त्रेण
रामनाम्नाभिरक्षितम् रामनाम्नाभिरक्षितम् यः कण्ठे धारयेत् तस्य यः कण्ठे धारयेत् तस्य करस्थाः सर्वसिद्धयः करस्थाः सर्वसिद्धयः वज्रपैजरनामेदम् वज्रपैजरनामेदम् यो रामकवचं स्मरेत् यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः राम रक्षामि मां हरः तथा लिखितवान् प्रातः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणाम् आरामः कल्पवृक्षाणाम् विरामः सकलापदाम् विरामः सकलापदाम् अभिरामस्त्रिलोकानाम् अभिरामस्त्रिलोकानाम् रामश्रीमान् सनः प्रभुः रामश्रीमान् सनः प्रभुः तरुणौ रूपसम्पन्नौ तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ चीरकृष्णाजिनाम्बरौ फलमूलाशिनौ दान्तौ फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानाम् शरण्यौ सर्वसत्त्वानाम् श्रेष्ठौ सर्वधनुष्मताम् श्रेष्ठौ सर्वधनुष्मताम् रक्षः कुलनिहन्तारौ रक्षः कुलनिहन्तारौ त्रायेतान्नो रघूत्तमौ त्रायेतान्नो रघूत्तमौ आत्तसज्जधनुषा विशुस्पृशा आत्तसज्जधनुषा विशुस्पृशा वक्षयाशुगनिषङ्गसङ्गिनौ वक्षयाशुगनिषङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणा रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छताम् वग्रतः पथि सदैव गच्छताम् सन्नद्धः कवची खड्गी सन्नद्धः कवची खड्गी चापबाणधरो युवा चापबाणधरो युवा गच्छन् मनोरथोऽस्माकम् गच्छन् मनोरथोऽस्माकम् रामः पातु स लक्ष्मणः रामः पातु स